पर्याप्तम्। इमां बाधां सोढुं न शक्नोमि। अहम् एका भ्रान्तिः। अहम् एवं जीवितुम् अनर्हा। भवती निश्चयेन मृत्युमिच्छति वा? भवती का अवरोधं मा कल्पयतु। अहम् अवरोधं कल्पयितुं न आगतवती, परन्तु भवत्यै एकं सत्यं वक्तुमिच्छामि। पश्यतु, कुटुम्बे एकः जनः मृत्युं प्राप्स्यति चेत् कुटुम्बजनाः रुदन्ति। किञ्चित् समयानन्तरे ते अपि गच्छन्ति। अत्र केवलं भस्ममेव अवशिष्टं भवति। प्रातःकाले वार्तापत्रिकावाहकाः पत्रिकां गृहं प्रापयत्येव। आपणाः उद्घाटिताः भवन्त्येव। सर्वत्र व्यापाराः यथावत् आरब्धाः भवन्त्येव। लोकयानानि, मेट्रोयानानि, छात्राः यथाविधि स्वकार्येषु प्रवृत्ताः भवन्त्येव। दूरदर्शन्याः चर्चाः यथावत् प्रचलन्त्यः भवन्त्येव। एका सञ्चलनवार्ता एवं वार्तावाहिन्यः अन्यस्मिन् विषये दृष्टिं प्रसारयन्त्येव। चलनचित्राणां चित्रीकरणं प्रचलन्त्येव। आध्यात्मिकतायाः प्रसारार्थं सन्यासिनः, योगिनः, ज्ञानिनः च यथाशक्ति भक्तेभ्यः जीवनस्य उद्देश्यानि, लक्ष्यानि च प्रबोधयन्त्येव। सौन्दर्यशाला, भोजनशाला, मनोरञ्जनशाला, मधुशाला सर्वे चलन्त्येव भवन्ति। सुवर्णाक्षी, इदानीं चिन्तयतु, त्वं किं कर्तुमिच्छसि? सा का वर्तते वा न वा? नो चेत् मम मनः एव मया सह एतावत् पर्यन्तं सम्भाषणम् अकरोत् वा? अहं न भवामि चेदपि अयं प्रपञ्चः यथा पूर्वं प्रचलति एव। परन्तु जीवित्वा किमपि परिवर्तनम् आनयामः चेत् सः खलु जीवनस्य परमार्थः। जीवनं न स्थगति। जीवनं यथा परिवर्तनं भवेत् तथा जीवितुं प्रयत्नं करोतु।